चरकसंहिता चिकित्सास्थानम् एकादशोऽध्यायः। क्षतक्षीणचिकित्सितम्। अथातः क्षतक्षीणचिकित्सितं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। उदारकीर्तिर्ब्रह्मर्षिरात्रेयः परमार्थवित् क्षतक्षीणचिकित्सार्थमिदमाह चिकित्सितम्। धनुषायस्यतोऽत्यर्थं भारमुद्वहतो गुरुं पततो विषमोच्चेभ्यो बलिभिः सह युध्यतः। वृषं हयं वा धावन्तं दम्यं वान्यन्निगृह्णतः शिलाकाष्ठाश्मनिर्घातान् क्षिपतो निघ्नतः परान्। अधीयानस्य वात्युच्चैर्दूरं वा व्रजतो द्रुतं महानदीं वा तरतो हयैर्वा सह धावतः। सहसोत्पततो दूरं तूर्णैः चातिप्रनृत्यतः तथान्यैः कर्मभिः क्रूरैर्भृशमभ्याहतस्य च। विक्षते वक्षसि व्याधिर्बलवान् समुदीर्यते स्त्रीषु चातिप्रसक्तस्य रूक्षाल्पप्रमिताशिनः। उरो विरुज्यते तस्य भिद्यतेऽथ विभज्यते प्रपीड्येते ततः पार्श्वे शुष्यत्यङ्गं प्रवेपते। क्रमाद्वीर्यं बलं वर्णो रुचिरग्निश्च हीयते ज्वरो व्यथा मनोदैन्यं विड्भेदोऽग्निवधादपि। दुष्टः श्यावः सुदुर्गन्धः पीतो विग्रथितो बहुः कासमानस्य च श्लेष्मा सरक्तः संप्रवर्तते। स क्षतः क्षीयतेत्यर्थं तथा शुक्रौजसोः क्षयात्। अव्यक्तं लक्षणं तस्य पूर्वरूपमिति स्मृतम्। उरोरुक्षोणितच्छर्दिः कासो वैशेषिकः क्षते क्षीणे सरक्तमूत्रत्वं पार्श्वपृष्ठकटिग्रहः। अल्पलिङ्गस्य दीप्ताग्नेः साध्यो बलवतो नवः परिसंवत्सरो याप्यः सर्वलिङ्गन्तु वर्जयेत्। उरो मत्वा क्षतं लाक्षां पयसा मधुसंयुतां सद्य एव पिबेज्जीर्णे पयसाद्यात् स शर्करम्। पार्श्ववस्तिरुचिचाल्पपित्ताग्निस्तां सुरायुतां भिन्नविट्कः समुस्तातिविषापाठां सवत्सकाम्। लाक्षां सर्पिर्मधुच्छिष्टैः जीवनीयगणं सितां त्वक्षीरीं समितां क्षीरे पक्त्वा दीप्तानलः पिबेत्। इक्ष्वालिकाबिसग्रन्थि पद्मकेशरचन्दनैः श्रुतं पयो मधुयुतं सन्धानार्थं पिबेत् क्षति। यवानाय चूर्णमादाय क्षीरसिद्धं घृतप्लुतं ज्वरे दाहे सिताक्षौद्रसक्तून् वा पयसा पिबेत्। मधुकमधुकद्राक्षा त्वक्षीरी पिप्पली बलाः काशीपार्श्वास्थिशूली च लिह्यात् सघृतमाक्षिकाः। एलापत्रत्वचोर्धाक्षाः पिप्पल्यर्धफलं तथा सितामधुकखर्जूरमृद्विकाश्च फलोन्मिताः। सैचूर्ण्यमधुना युक्ता गुटिकाः सम्प्रकल्पयेत् अक्षमात्रान् ततश्चैकां भक्षयेन्ना दिने दिने। कासं श्वासै ज्वरं हिक्काय छर्दिं मूर्च्छां मदं भ्रमं रक्तनिष्ठीवनं तृष्णां पार्श्वशूलमरोचकम्। शोषप्लीहाढ्यवातांश्च स्वरभेदं क्षतं क्षयं गुटिका तर्पणी वृषा रक्तपित्तै च नाशयेत् इति एलादिगुटिका। रक्तेऽतिवृत्ते दक्षाण्डैयूषैस्तोयेन वा पिबेत् चटकाण्डरसं वापि रक्तं वा छागजाङ्गलम्। चूर्णं पौनर्नवं रक्तशालितण्डुलशर्करं
रक्तष्ठीवि पिबेत् सिद्धं द्राक्षारसपयोघृतैः मधुकमधुकक्षीरसिद्धं वा तण्डुलीयकं मूढवातस्त्वजामेदः सुराभृष्टं ससैन्धवम् क्षामः क्षीणः क्षतोरस्कस्त्वनिद्रः सबले निले श्रुतक्षीरसरेणाद्यात् सक्षौद्रघृतशर्करम् शर्करायवगोधूमौ जीवकर्षभकौ मधु श्रुतक्षीरानुपानौ वा लिह्यात् क्षीणः क्षतीकृशः क्रव्यादमांसनिर्यूहं घृतभृष्टं पिबेच्च सः पिप्पलीक्षौद्रसंयुक्तं मांसशोणितवर्धनम् न्यग्रोधोदुम्बराश्वत्थप्लक्षशालप्रियङ्गुभिः तालमस्तकजम्बूत्वक्प्रियालैश्च सपद्मकैः साश्वकर्णैः श्रुतात् क्षीरादद्याज्जातेन सर्पिषा शाल्योदनं क्षतोरस्कः क्षीणशुक्रश्च मानवः यष्ट्याह्वनागबलयोः क्वाथे क्षीरसमं घृतं पयस्यापिप्पलीवांशी कल्कसिद्धं क्षते शुभम् कोललाक्षारसे तद्वत् क्षीराष्टगुणसाधितं कल्कैः कट्वङ्गदार्वी त्वग्वत्सकत्वक्फलैर्घृतम् जीवकर्षभकौ वीराय जीवन्तीन्नागरं शटीं चतस्रः पर्णिनीर्मेदे काकोल्यौ द्वे निदिग्धिके पुनर्नवे द्वे मधुकमात्मगुप्तां शतावरीं रुद्धिं परूषकं भार्गीं मृद्वीकां बृहतीं तथा शृङ्गाटकं तामलकीं पयस्यां पिप्पलीं बलां बदराक्षोटखर्जूरवातामाभिषुकाण्यपि फलानि चैव मादीनि कल्कान् कुर्वीत कार्षिकान् धात्रीरसविदारीक्षुच्छागमांसरसं पयः कुर्यात् प्रस्थोन्मितं तेन घृतप्रस्थं विपाचयेत् प्रस्थार्धं मधुनः शीते शर्करार्धतुलान् तथा द्विकार्षिकाणि पत्रैला हेमत्वं मरिचानि च विनीय चूर्णितं तस्माल्लिह्यान्मात्रां सदा नरः अमृतप्राशमित्येतन्नराणाममृतं घृतं सुधामृतरसं प्राश्यं क्षीरमांसरसाशिना नष्टशुक्रक्षतक्षीणदुर्बलव्याधिकर्षितान् स्त्रीप्रसक्तान् कृशान् वर्णस्वरहीनांश्च बृंहयेत् कासहिक्का ज्वरश्वासदाहतृष्णास्रपित्तनुत् पुत्रदं वमिमूर्च्छाहृद्योनिमूत्रामयापहम् इति अमृतप्राशघृतम् श्वदंष्ट्रोशीरमैजिष्ठा काश्मर्यकतृणं दर्भमूलं पृथक्पर्णीं पलाशर्षभकौ स्थिरां पलिकं साधयेत्तेषां रसे क्षीरचतुर्गुणे कल्कः स्वगुप्ता जीवन्ती मेदर्षभकजीवकैः शतावर्युद्धिमृद्विका शर्करा श्रावणीबिसैः प्रस्थः सिद्धो घृताद्वातपित्तहृद्द्रवशूलनुत् मूत्रकृच्छ्रप्रमेहार्षः कासशोषक्षयापहः धनुः स्त्रीमध्यभाराध्वखिन्नानां बलमांसदः इति श्वदंष्ट्रादिघृतम् मधुकाष्टफलद्राक्षाप्रस्थक्वाथे घृतं पचेत् पिप्पल्यष्टफले कल्के प्रस्थं सिद्धे च शीतले पृथगष्टफलं क्षौद्रशर्कराभ्यां विमिश्रयेत् समसक्तु क्षतक्षीणे रक्तगुल्मे च तद्धितम् धात्रीफलविदारीक्षुजीवनीयरसैर्घृतं
अजागोपयसोश्चैव सप्तप्रस्थान् पचेद्भिषक् सिद्धशीते सिताक्षौद्रद्विप्रस्थं विनयेच्च तत् यक्ष्मापस्मारपित्तासृक्कासमेहक्षयापहम् वयःस्थापनमायुष्यं मांसशुक्रबलप्रदम् घृतन्तु पित्तेभ्यधिके लीयाद्वातेऽधिके पिबेत् लीढन्निर्वापयेत् पित्तमल्पत्वाद्धन्ति नानलम् आक्रामत्यनिलं पीतमूष्माणन्निरुणद्धि च क्षामक्षीणकृशाङ्गानामेतान्येव घृतानि तु त्वक्षीरी शर्करालाजचूर्णैः स्त्यानानि योजयेत् सर्पिर्गुणान् समध्वंसाय जग्ध्वा चानुपयः पिबेत् रेतो वीर्यं बलं पुष्टिं तैराशुतरमाप्नुयात् इति सर्पिर्गुणाः बलाविदारीर्हस्वा च पैंचमूली पुनर्नवा पैंचानां क्षीरिवृक्षाणां शुङ्गामुष्ट्यंशका अपि येषां कषाये द्विक्षीरे विदार्याजरसांशिके जीवनीयैः पचेत्कल्कैरक्षमात्रैर्घृताढकम् सीताफलानि पूते च शीते 32 क्षिपेत् गोधूमपिप्पलीवांशी चूर्णं शृङ्गाटकस्य च समाक्षिकं कौडविकं तत्सर्वं खजमूर्च्छितं स्त्यानं सर्पिर्गुडान् कृत्वा भूर्जपत्रेण वेष्टयेत् तानि जग्ध्वा पलिकान् क्षीरं मद्यं वानुपिबेत् कफे शोषे कासे क्षते क्षीणे श्रमस्त्रीभारकर्षिते रक्तनिष्ठीवने तापे पीनसे चोरसि स्थिते शस्ताः पार्श्वशिरः शूले भेदे च स्वरवर्णयोः इति द्वितीयसर्पिर्गुणाः त्वक्षीरी श्रावणी द्राक्षा मूर्वर्षभकजीवकैः वीरर्धिक्षीरकाकोली बृहती कपिकच्छुभिः खर्जूरफलमेदाभिः क्षीरपिष्टैः फलोन्मितैः धात्रीविदारीक्षुरसप्रस्थैः प्रस्थं घृतात् पचेत् शर्करार्धतुलां शीते क्षौद्रार्धप्रस्थमेव च दत्त्वा सर्पिर्गुणान् कुर्यात् कासहिक्काज्वरापहान् यक्ष्माणन्तमकं श्वासं रक्तपित्तं हलीमकं शुक्रनिद्राक्षयं तृष्णां हन्युः कार्श्यं सकामलम् इति तृतीयाः सर्पिर्गुणाः नवमामलकं द्राक्षामात्मगुप्तां पुनर्नवां शतावरीं विदारी च समङ्गां पिप्पलीं तथा पृथक् दशफलान् भागान् फलान्यष्टौ च नागरात् यष्ट्याह्वसौवर्चलयोर्द्विपलं मरीचस्य च क्षीरतैलघृतानायि च त्र्याढके शर्कराशते क्वथिते तानि चूर्णानि दत्त्वा बिल्वसमान् गुडान् कुर्यात्तान् भक्षयेत् क्षीणः क्षतः शुष्कश्च मानवः तेन सद्यो रसादीनां वृद्ध्या पुष्टिं स विन्दति इति चतुर्थसर्पिर्गुणाः गोक्षीरार्धाढकं सर्पिः प्रस्थमिक्षुरसाढकं विदार्याः स्वरसात् प्रस्थं रसात् प्रस्थै च तैत्तिरात् दद्यात् सिद्ध्यति तस्मिंस्तु पिष्टानिक्षुरसैरिमान् मधुकपुष्पकुडवं प्रियालकुडवं तथा कुडवार्धं तुगाक्षीर्याः खर्जूराणायि च 20 पृथक् बिभीतकानायि च पिप्पल्याश्च चतुर्थिकाम् 30 फलानि खण्डाच्च मधुकात् कर्षमेव च तथार्धपलिकान्यत्र जीवनीयानि दापयेत् सिद्धेऽस्मिन् कुडवं क्षौद्रं शीते क्षिप्त्वाथ मोदकान्
कारयेन्मरिचाजाजीपलचूर्णावचूर्णितान् वातासृक्पित्तरोगेषु क्षतकासक्षयेषु च शुष्यतां क्षीणशुक्राणां रक्ते चोरसि संस्थिते कृशदुर्बलवृद्धानां पुष्टिवर्णबलार्थिनां योनिदोषकृतस्रावहतानाय चापि योषिताम् गर्भार्थिनीनां गर्भश्च स्रवेद्यासां म्रियेत वा धन्या बल्या हितास्ताभ्यः शुक्रशोणितवर्धनाः इति पञ्चमसर्पिर्मोदकाः। बस्तिदेशे विकुर्वाणे स्त्रीप्रसक्तस्य मारुते वातघ्नान् बृहणान् वृषान् योगांस्तस्य प्रयोजयेत् शर्करापिप्पलीचूर्णैः सर्पिषामाक्षिकेण च संयुक्तं वा श्रुतं क्षीरं पिबेत् कासज्वरापहम् फलाम्लं सर्पिषाभृष्टं विदारीक्षुरसे श्रुतं स्त्रीषु क्षीणः पिबेद्यूषै जीवनं ब्रूहणं परम् सक्तूनां वस्त्रपूतानां मन्थं क्षौद्रघृतान्वितं यवान्नसात्म्यो दीप्ताग्निः क्षतक्षीणः पिबेन्नरः जीवनीयोपसिद्धं वा जाङ्गलं घृतभर्जितं रसं प्रयोजयेत् क्षीणे व्यञ्जनार्थं सशर्करम् गोमहिष्यश्वनागाजैः क्षीरैर्मांसरसैस्तथा यवान्नं भोजयेद्यूषैः फलाम्लैर्घृतसंस्कृतैः दीप्तेऽग्नौ विधिरेषः स्यान्मन्दे दीपनपाचनः यक्ष्मिणां विहितो ग्राही भिन्ने शकृति चेष्यते पलिकं सैन्धवं शुण्ठी द्वे च सौवर्चलात्पले कुडवांशानि वृक्षाम्लं दाडिमं पत्रमर्जकात् एकैकं मरिचाजाज्योर्धान्यकात् द्वे चतुर्थिके शर्करायाः फलान्यत्र दश द्वे च प्रदापयेत् कृत्वा चूर्णमतो मात्रामन्नपाने प्रयोजयेत् रोचनं दीपनं बल्यं पार्श्वार्तिश्वासकासनुत् इति सैन्धवादिचूर्णम् एका षोडशिका धान्या द्वे द्वे जाज्यजमोदयोः ताभ्यां दाडिमवृक्षाम्लं द्विर्द्विः सौवर्चलात् फलम् शुण्ठ्याः कर्षन्दधित्थस्य मध्यात्पञ्चफलानि च तच्चूर्णं षोडशफले शर्कराया विमिश्रयेत् षाडवोऽयं प्रदेयः स्यादन्नपानेषु पूर्ववत् मन्दानले शकृद्भेदे यक्ष्मिणाम् अग्निवर्धनः इति षाडवः पिबेन्नागबलामूलमर्धकर्षविवर्धितं फलं क्षीरयुतं मासं क्षीरवृत्तिरनन्नभुक् एष प्रयोगः पुष्ट्यायुर्बलारोग्यकरः परः मण्डूकपर्ण्याः कल्पोऽयं शुण्ठीमधुकयोस्तथा यद्यत्सन्तर्पणं शीतमविदाहि हितं लघु अन्नपानं निषेव्यन्तत्क्षतक्षीणैः सुखार्थिभिः यच्चोक्तं यक्ष्मिणां पथ्यं कासिनां रक्तपित्तिनां तच्च कुर्यादवेक्ष्याग्निं व्याधिं सात्म्यं बलं तथा उपेक्षिते भवेत्तस्मिन्ननुबन्धो हि यक्ष्मणः प्रागेवागमनात् तस्य तस्मात्तन्त्वरया जयेत् तत्र श्लोकौ क्षतक्षयसमुत्थानं सामान्यपृथगाकृतिम् असाध्ययाप्यसाध्यत्वं साध्यानां सिद्धिमेव च उक्तवान् ज्येष्ठशिष्याय क्षतक्षीणचिकित्सिते तत्त्वार्थविद्वीतरजस्तमोदोषः पुनर्वसुः इत्यग्निवेशकृते तन्त्रे अप्राप्ते दृढबलपूरिते चिकित्सितस्थाने क्षतक्षीणचिकित्सितं नाम 11 अध्यायः।